जय श्री कुलदेवता। जब कुंडली के दोष, पितरों की असंतुष्टि और अदृश्य कारण जीवन को रोकने लगे, तब यह पाठ शिव कृपा से दोषों को शांत करने में सहायक होता है। ग्रह दोष, पितृदोष और अनजानी बाधाओं की शांति के लिए इस शिव ग्रह शांति स्तोत्र के 11 पाठ श्रद्धा और स्थिर मन से सुने। तो आइए प्रारंभ करते हैं इस स्तोत्र पाठ को। श्री शिवग्रह शांति स्तोत्रम्। शिवं शान्तं महादेवं सर्वग्रह विनायकं नमामि शरणं नित्यं सर्वदोष प्रशान्तये। आदित्य चन्द्र संकाशं भौम बुध गुरुप्रियं शुक्र शनि समायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतु भयत्रस्तं जनं पश्यति यः प्रभुः करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा कालेश्वरः सदेवो मे चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान्नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान् शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदाशिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता शिवाज्ञया प्रवर्तन्ते तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। शिवं शान्तं महादेवं सर्वग्रह विनायकं नमामि शरणं नित्यं सर्वदोष प्रशान्तये। आदित्य चन्द्र संकाशं भौम बुध गुरुप्रियं शुक्र शनि समायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतु भयत्रस्तं जनं पश्यति यः प्रभुः करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा कालेश्वरः सदेवो मे चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान्नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान् शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदा शिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता शिवाज्ञया प्रवर्तन्ते। तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। शिवं शान्तं महादेवं सर्वग्रहविनायकं नमामि शरणं नित्यं सर्वदोषप्रशान्तये। आदित्यचन्द्रसङ्काशं भौमबुधगुरुप्रियं शुक्रशनिसमायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतुभयत्रस्तं जनं पश्यति यः प्रभुः करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा कालेश्वरः स देवो मे चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान् नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान् शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदा शिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता शिवाज्ञया प्रवर्तन्ते तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। शिवं शान्तं महादेवं सर्वग्रहविनायकं नमामि शरणं नित्यं सर्वदोषप्रशान्तये। आदित्यचन्द्रसङ्काशं भौमबुधगुरुप्रियं शुक्रशनिसमायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतुभयत्रस्तं जनं पश्यति यः प्रभुः करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा कालेश्वरः स देवो मे चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान् नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान् शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदा शिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता शिवाज्ञया प्रवर्तन्ते तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। शिवं शान्तं महादेवं सर्वग्रहविनायकं। नमामि शरणं नित्यं सर्वदोषप्रशान्तये। आदित्यचन्द्रसङ्काशं भौमबुधगुरुप्रियं शुक्रशनिसमायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतुभयत्रस्तं जनं पश्यति यः प्रभुः करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा कालेश्वरः स देवो मे चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान्नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान् शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदाशिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता शिवाज्ञया प्रवर्तन्ते तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। शिवं शान्तं महादेवं सर्वग्रहविनायकं नमामि शरणं नित्यं सर्वदोषप्रशान्तये। आदित्यचन्द्रसङ्काशं भौमबुधगुरुप्रियं शुक्रशनिसमायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतुभयत्रस्तं जनं पश्यति यः प्रभुः करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा कालेश्वरः स देवो मे चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान्नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान् शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदा शिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता शिवाज्ञया प्रवर्तन्ते तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। शिवं शान्तं महादेवं सर्वग्रहविनायकं नमामि शरणं नित्यं सर्वदोषप्रशान्तये। आदित्यचन्द्रसङ्काशं भौमबुधगुरुप्रियं शुक्रशनिसमायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतुभयत्रस्तं जनं पश्यति यः प्रभुः। करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा। कालेश्वरः स देवो मे चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान्नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान् शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदाशिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता। शिवाज्ञया प्रवर्तन्ते तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता। इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। शिवं शान्तं महादेवं सर्वग्रहविनायकं नमामि शरणं नित्यं सर्वदोषप्रशान्तये। आदित्यचन्द्रसङ्काशं भौमबुधगुरुप्रियं शुक्रशनिसमायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतुभयत्रस्तं जनं पश्यति यः प्रभुः। करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा। कालेश्वरः स देवो मे चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान्नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान् शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदाशिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता। शिवाज्ञया प्रवर्तन्ते तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता। इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। शिवं शान्तं महादेवं सर्वग्रहविनायकं नमामि शरणं नित्यं सर्वदोषप्रशान्तये। आदित्यचन्द्रसङ्काशं भौमबुधगुरुप्रियं शुक्रशनिसमायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतुभयत्रस्तं जनं पश्यति यः प्रभुः। करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा। कालेश्वरः स देवो मे। चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान्नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान् शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदाशिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता शिवाज्ञया प्रवर्तन्ते तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। शिवं शान्तं महादेवं सर्वग्रहविनायकं नमामि शरणं नित्यं सर्वदोषप्रशान्तये। आदित्यचन्द्रसङ्काशं भौमबुधगुरुप्रियं शुक्रशनिसमायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतुभयत्रस्तं जनं पश्यति यः प्रभुः करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा कालेश्वरः स देवो मे चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान्नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान् शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदा शिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता शिवाज्ञया प्रवर्तन्ते तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। शिवं शान्तं महादेवं सर्वग्रहविनायकं नमामि शरणं नित्यं सर्वदोषप्रशान्तये। आदित्यचन्द्रसङ्काशं भौमबुधगुरुप्रियं शुक्रशनिसमायुक्तं शिवं वन्दे जगद्गुरुं। राहुकेतुभयत्रस्तं जनं पश्यति यः प्रभुः करुणया समाश्वास्य शिवः पातु सदा शिवः। ग्रहाणां कलहं नाश्य शान्तिं ददाति यः सदा कालेश्वरः स देवो मे चित्ते तिष्ठतु शङ्करः। जन्मकाले स्थितान् ग्रहान् कर्मबन्धनकारिणः शिवदृष्ट्या विमुञ्चन्ते तान्नमामि महेश्वरम्। उद्भूतव्याधिदुःखानि ग्रहदोषसमुद्भवान्। शिवस्मरणमात्रेण शम्यन्ते नात्र संशयः। दारिद्र्यभयविघ्नानि मानसानि च यानि वै ग्रहयोगप्रसूतानि हरत्येव सदाशिवः। गृहकार्ये विवादेषु यानेषु च गृहेषु च ग्रहपीडां प्रशम्याशु शिवः शान्तिं प्रयच्छति। न च ग्रहा स्वयं कर्ता न च दोषप्रदः स्मृता शिवाज्ञया प्रवर्तन्ते तान् वन्दे विश्वकारणम्। शिवे भक्तिः स्थिरा यस्य ग्रहा तस्य वशं गता इति मे निश्चितां बुद्धिः नमामि तमहं शिवम्। श्री शिवग्रह शान्ति स्तोत्रम्। श्री शिवार्पणमस्तु।